समत सर्वदा आदिं समदानो राजतां दीर्घमायुः नमो नमो भवति जायमानोन्नाङ्केतुषामे चिक्रे भागं देवेभ्यो ददाचायं चन्द्रमा स्थिरति दीर्घमायुः आपवन्दन्तु जीवसे दीर्घायुत्वाय वचसे यस्वाधागिरिणामन्यमानो मच्चं मच्योजोऽहमिमि जातवेदो यशोऽस्मासु देहि प्रजापरिज्ञामृतत्वमस्याम् यस्मेत् परं सुकृते जातवेदो लोकमग्ने क्रमस्यानो अस्मिनकं सपुत्रणं वीरवन्तं गोमन्तकं रजनसुदे स्वस्ति सम्भाषिञ्चामि शापजामायि धरञ्च दक्षिणकलसमादाय प्राक्कलसे किञ्चित् किञ्चिदोदकनिलीयते दीर्घमायुरस्तु मनस्समाधीयतां सामाहितमनसस्मः प्रसीदन्तु भवन्तः प्रसन्नाः स्मः शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु विज्ञमस्तु आयुष्यमस्तु आरोग्यमस्तु स्वस्थ समकर्मास्तु कर्मसमुद्रस्तु पुत्रसमुद्रस्तु वेदसमुद्रस्तु शास्त्रसमुद्रस्तु यजमानस्य गृहे धनधान्यसमुद्रस्तु इष्टसम्पदस्तु ईशान्यां बहिर्देशे अनिष्टदर्शनमस्तु यत्पापं तत्प्रदमस्तु यस्त्रेयस्तदस्तु शुक्रांगारकपद बृहस्पतिनेश्वराहुकेतु सोमसहित आदित्यपरोगा सर्वे ग्रहा प्रियन्ता तिथिकरण मुहूर्त जन्म नक्षत्र दिक्देवता प्रियन्ता नैऋत्यान्तिसि साम्यन्तु घोराणि साम्यन्तु पापानि साम्यन्तु यतयः प्रधान कलशे शिवानि वर्धन्ता शिवार्थमस्सन्तु शिवा ओषधयस्सन्तु शिवा वनस्पतयस्सन्तु अहोरात्रे शिवे स्याताम् उत्तरे शुभकर्मण्य विघ्नमस्तु उत्तरोत्तर महाराभिवृद्धिरस्तु उत्तरोत्तर शुभाक्रिया सम्पद्यन्ताम् अग्निपुरोगा विश्वे देवाच्च प्रियन्ताम् माहेश्वरी पुरोगा मातर प्रियन्ताम् इंद्र पुरोगा मरुद्गणा प्रियन्ताम् वसिष्ठ पुरोगा ऋषिगणा प्रियन्ताम् श्री विष्णु पुरोगा सर्वे देवाश्च प्रियन्ताम् आदित्य पुरोगा सर्वे ग्रहाश्च प्रियन्ताम् ऋषयश्चन्दा गुष्याचार्या वेदा यज्ञा दक्षिणाश्च प्रियन्ताम् ब्रह्मच ब्राह्मणाश्च प्रियन्ताम् ब्रह्मा विष्णु महेश्वराश्च प्रियन्ताम् श्रद्धे मेदे प्रियताम् प्रीतान् भगवान् नारायणः प्रीतान् भगवान् वज्रन्यः प्रीतान् भगवान् स्वामी महासेनः प्रीतान् भगवान् पितामहः सत्यायेता आशिषसन्तु पुण्याः काला वाच्यन्ता उद्गादेव सपने सावगायसि ब्रह्मपुत्रेव सपने सकुन्दसि ऋषे वाजिसुप्तिरभिज्य सर्वतो सकले भद्रमावदा विस्मतो सकले पुण्यमावदा याज्ञाद्वज्रवैराज्ञा पुण्यामेव लक्ष्मीं संभावयति पुण्यां लक्ष्मीं संस्कुरुते यत्पुण्यं नक्षत्रं तद्भक्कुर्वीतमपुषं यथा वै सूर्य उदेति अध नक्षत्रं नैति यावत् तत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् दुर्वेदित्कार्यः स्यात् ॐ पुण्याहं एव कुरुते ॐ पुण्याहं भवन्तो ब्रवन्तु ॐ पुण्याहं स्वस्तये वायुं प्रवामहे सोमो सर्वगणस्वस्तये स्वस्तयादित्या सोमवन्दनः आदित्योदयेति स्वस्तये वेद प्रियजन्ति स्वस्तिज्जन्ति स्वस्तिज्जन्ति स्वस्तिन इन्द्रोर्लस्रवाः स्वस्तिन पूषा विश्ववेदाः स्वस्तिन सारिक्षो अरिष्टनेमिः स्वस्तिनो बृहस्पति ददातु अष्टो देवानां सौम्यासः चतुस्रो देवी रत्नात्रविष्टा ते यज्ञंबान्तरसपरस्था संवत्सरेण मृतग्धु स्वस्ति అందరూ కూడా నమస్కారం చేస్తూ చెప్పండి మహ్యం సహ కుటుంబాయ శుద్ధి వృద్ధి అభ్యుదయ కర్మణి మహాజన నమః కుర్వాణాయ ఆశీర్వచనం అపేక్ష మానాయ ఆయుష్మదే స్వస్తి భవంతః ब्रुवन्तु आयुष्मदे स्वस्ति वो स्वस्ति वामदक्षिणहस्ताभ्यां समागमधाधरेतु स्वस्ति पुण्याः समृद्धिरस्तु वरसम्पूर्णमस्तु परमशिवगोत्राभिवृद्धिरस्तु शान्तिपुष्टिञ्जुष्टिञ्चास्तु पुनरपि गोब्राह्मणेभ्यः शुभं भवतु इष्टसम्पदस्तु सर्वसम्पदस्तु ओम यान देवा पवित्रेण आत्मानं प्रचोदता तेन सहस्रदा
इत्यर्थम् श्री सिद्धि बुद्धि समेत वरसिद्धि विनायक स्वामी देवता दिव्य कल्याण महोत्सवाख्यं कर्मणि प्रथमतः वरपूजां करिष्ये।